பக்த கோழிகள் அவர்களுக்கு அனைவருக்கும் சீனிவாச கிருஷ்ணாவின் பணிவன்புடன் வணக்கத்தை தெரிவித்து இந்த கார்த்திகை தீப திருநாளில் திவ்யா கார்த்திகேயன் அவர்களின் தெய்வீக அருக்குறில் விஷ்ணு சவசம் நாமம் முழுவதும் வரிகளுடன் உங்களுக்கு அர்ப்பணிப்பதில் பெருமைப்படுகிறேன் வணக்கம் முருகனடியார்கள் சீனிவாசன் शुक्लां वरधरं विष्णुं ससिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्सर्वविघ्नो भशान्तये यस्य स्रवरवक्राद्या पारिषत्या परशतं विघ्नं निघ्नं सततं विश्वक्सेनं तमाश्रये व्यासं वशिष्ठनप्तारं सक्ते पौत्रमकल्मषं पराशरात्मजं मन्दे सुखदादं तपोनितिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैसम्बायनौ उवाच श्रुत्वा धर्मानशेषेण न पावनानि च सर्वचः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरौ उवाच किमेकं दैवतं लोके किं वाभ्येकं परायणं स्तुवन्तं कं कमर्च्यन्त प्राप्नुयुर्माणवाशुभम् को धर्म सर्वधर्माणां भवतः परमो मतः किं जन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सहस्रेण पुरुषः सततोदितः तमेव चाचय नित्यं भक्त्या पुरुषमव्ययं ध्यायं स्तुवन्नमस्यं च च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखाधिको भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरक्षैन्नरः परमम्यो महत्तेजः परमम्यो महत्तपः परमम्यो महद्ब्रह्म परमम्यः परायणम् पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योगयः पिता यदः सर्वाणि भूतानि भवन्यादियुगागमे यस्मिं च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापवयावहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः ऋषिभिपरिगीतानि तानि वश्यामि भूतये शिशुर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुक्तदा देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्त्य देवकिनन्दनः तृसामाहृदयम् तस्य शान्त्ये विनियुज्यते विष्णुर् विष्णुम् जिष्णुम् महाविष्णुम् प्रभ विष्णुम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो बाणुति बीजम् देवकीनन्दनसृष्टेरिसक्तिः उत्तवक्षोभनो देवैति परमो मन्त्रः सङ्गभृन्नन्दकीचक्रीदि कीलकं सा रङ्गदन्वा गदाधरैद्यश्रं प्रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामदस्सामेदिकवचम् आनन्दं परब्रह्मेदि योनिः ऋदुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजबे विनियोगः ्यानम् क्षीरोदन्वप्रदेशे सुसिमनिविलसैकते मौतिकानां माला क्लुप्ता सनस्तस्फटिगमणिनिभै मण्डिताङ्गः सुप्रैरप्रैरदप्रैरुपरिविरचितै मुक्तबीयूसवश्रैः आनन्देन पुनयादरि नलिनगदा सङ्गपानिर्मुकुन्दः भूपादव्यस्य नाभिर्वेदसुरनिलच्छन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोध्यौर्मुखमपि गहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य भोगि सुरणरगगो भोगिगन्धर्वदैत्यै चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीसं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगसैनं पद्मनाभं सुरेशं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवस्ताङ्गं कौस्तुभोद्वासिताङ्गम् पुण्यो वेदं पुण्डरीकाय दाक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे ससङ्गचक्रं सकरीटकुण्डलं सपीतवर्षं सरसीरुहेषणं सहारवर्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा सुदुर्भुजम् ேன் அவர்களின் தெய்வீக இசைக்குரலில் உங்களை சந்திக்கும் வரை உங்களிடமிருந்து விடைபெறுவது முருகனடியார்கள் சிங்கிவாசன் விஸ்வநாதன் வணக்கம் வெற்றிவேல் முருனு கரோகரா வளிமணனு கரோகரா வெற்றிவேல்முருனுக்கு அரோகரா